श्रीहरि वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानंदं कृष्णं वंदे जगद्गुरुं ॐ श्री परमात्मने नमः श्रीमद्भगवद्गीतां अददादसोऽध्यायः अर्जुन उवाच एवं सततयुक्ताय भक्तास्त्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः श्रीभगवानुवाच मय्याव्येश्यमनो ये मान् नित्ययुक्ता उपासते श्रद्धया परयोपेदास्ते मे युक्ततमा मदाम् ये त्वक्षरं निर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थमचलं ध्रुवं सन्नियमेन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्लप्नुवन्ति मामेव सर्वभूतगिधेरदाः क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देववल्पिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्यमल्पराः अनन्येनैव योगेन मां ध्यायन्तौ वासते तेषामहं समुद्धर्था मृत्युसंसारसागराल् पवामि याचिराल् पार्था मय्यावेशितचेतसां मय्येव मनादल्शा मयि बुद्धिं निवेशया निविचक्षि मय्येव अधूतन्न संशयः अधचित्तं समादातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनज्जया अभ्यासे अप्यसमर्थोऽसि मल्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अद्वैतादप्यसक्तोऽसि कर्तुं मध्योगमाश्रिताः सर्वकर्मफलत्यागन् ततः गुरु यदात्मवान् वेयो हि ज्ञानमभ्यासात् ज्ञानाध्यानं विशिक्षते ध्यानकर्मफलत्यागच्छान्तिरनन्तरम् अद्दृष्टसर्वभूतानां मैत्रकरुण एव च निर्ममो निरहङ्कार समदुःखसुखक्षयी सन्तुष्टः सततं योगी यदात्मा दृढनिश्चयः मय्यर्पितमनोबुद्धि यो मल्पक्तः स मे प्रिया यस्मोन्नोदिजदो लोहो लोहोन्नोदिजदेजयः अर्षामर्षपयोदोगे मुक्तो यश्च च मे प्रियः अनपेक्षा सुचिर्दक्ष उदासीनो गतव्यतः सर्वारम्भपरित्यागी यो मल्पक्तः स मे प्रियः येन गृच्छति नादिष्टि न शोचति न कांक्षति शुभाशुभपरित्यागी भक्तिमान्य स्तमे प्रिया समश्चत्तो च मित्रे च तदा मानापमानयोः शीतोष्णसुखदुःखेषु समसङ्गविवर्जितः तुल्यनिन्दास्तु धर्मोनि सन्तुष्टो येन केनचित् अनिकेतस्थिरमधिर्भक्तिमान्मे प्रियो नर ये तु धर्मामृतमिदं यदोक्तं पर्युपास्यते श्रद्धदानामल्परमा भक्तास्ते दीव मे प्रियाः ॐ तत्सदि श्रीमल्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायः ॐ श्रीकृष्णार्पणमस्तु।
योगेशं सच्चिदानन्दं वासुदेवं व्रजप्रियं धर्मसंस्थापकं वीरं कृष्णं वन्दे जगद्गुरुं कृष्णं वन्दे जगद्गुरुं।